अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सांसदेभ्यः निर्मितं 84,000-संख्यासंयुतं बहुस्तरीय भवनपरिसरम् उद्घाटयेत्। प्रधानमन्त्री एतस्मिन् आवासपरिसरे सिन्दूरपादपारोपणमपि कुर्यात्। ततः श्रमिकैः सह संवादं संसाध्य तत्रत्यं जनसमूहमपि सम्बोधयेत्। कर्नाटक महाराष्ट्र हरियाणा राज्यानां मुख्य कार्यपालकाधिकारिणां ज्ञापनात् परं निर्वाचनायोगेन पुनरपि आम्रेडितः स्वनिर्णयः। उक्तम् अधुना अपि यथासमयं घोषणापत्रं समर्पयेत् राहुल गान्धिः। आहुस्वित् देशसमक्षं क्षमायाचनां कुर्यात् इति। संसदि अद्य अपि चर्चादिक्रमे कोलाहलस्य एव अनुमानम्। मतदातृसूचीप्रकरणादिकम् अवलम्ब्य विपक्षिसांसदाः अद्य संसदः आरभ्य निर्वाचनायोगं यावत् विरोधपरं पथप्रदर्शनं कुर्युः। भाजपा इत्येतेन दलेन सविरोधमुक्तं सर्वथा असमीचीनं हि संवैधानिकसंस्थाः आलक्ष्य प्रश्नोत्थापनम्। उत्तरकाशी जानपदे धराली क्षेत्रे साहाय्योद्धाराभियानं प्रवर्तमानम्। मुख्यमन्त्रिणः पुष्कर सिंह धामी इत्येतस्य अनुसारम् अग्रिमदिनद्वये सामान्यीकरणं स्यात् मार्गसम्पर्कसौविध्यानां। तावत् प्राकृतिकापदया जातायाः क्षतेः आकलनाय संघटितायाः समितेः पार्श्वे 7 दिवसाः। अथ इस्रायेलदेशस्य प्रधानमन्त्रिणः नेतन्याहू इत्येतस्य वक्तव्यविशेषः अनतिचिरं स्यात् गाजा क्षेत्रे अस्मदधिकारः। तावत् संयुक्तराष्ट्रसुरक्षापरिषद् एतद्वक्तव्यमभिलक्ष्य प्रकटितवती चिन्ताम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 10 वादने नवदिल्ल्याः बाबा खड्ग सिंह मार्गं निकषा सांसदेभ्यः निर्मितानि 84,100-संख्याकानि नूतनानि टाइप 7 इत्येवं प्रकारकाणि बहुस्तरीयाणि भवनानि उद्घाटयेत्। सांसदेभ्यः आवासस्य अभावदृष्ट्या एतस्मिन् आधुनिकपरिसरे सर्वाः आवश्यकसुविधाः हरितप्रविधिप्रयोगसहिताः दिव्याङ्गानुकूलव्यवस्थाः च समुपपादिताः सन्ति। परिसरे तावत् समुचिता सुरक्षा व्यवस्था अपि समुपकल्पिता अस्ति। अद्य उद्घाटनावसरे प्रधानमन्त्री एतस्मिन् आवासपरिसरे सिन्दूरपादपारोपणं कुर्यात्, श्रमिकैः सह संवादं साधयेत् तथा जनसभामपि सम्बोधयेत् इति विशेषः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः बेंगलुरुनगरे वन्दे भारत एक्सप्रेस इत्याख्यानि 3 रेलयानानि हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तितवान्। बेंगलुरुतः बेलगावीनगरं प्रति, अमृतसरनगरात् कटरानगरं प्रति, नागपुरस्य अजनीस्थलात् पुणेनगरं प्रति च इत्येवं 3 रेलयानानि तेन ह्यः प्रवर्तितानि। एतानि द्रुतगतिसम्पन्नानि रेलयानानि क्षेत्रीयसम्पर्कं प्रकर्षेण वर्धयेयुः, यात्रासमये च नैयून्यमानयेयुः, सहैव यात्रिभ्यः विश्वस्तरीययात्रानुभवं च प्रदद्युः। तावत् प्रधानमन्त्रिणा नरेन्द्र मोदिना नम्मा मेट्रो रेलयानस्य येलो लाइन इत्येषः पीतरेखारूपः अन्यः प्रकृष्टः उपहारः अपि बेंगलुरुनागरिकेभ्यः प्रदत्तः। एतस्य नूतनस्य मेट्रो रेलमार्गस्य परिचालनारम्भेण दक्षिणबेंगलुरुनगरस्य औद्योगिकक्षेत्राणि यावत् उत्तमसम्पर्कः साम्प्रतम् इतोपि सौविध्यमयः स्यात्। प्रधानमन्त्रिणा नरेन्द्र मोदिना गतदिने बेंगलुरुनगरे 4 राज्यानां कृते 3 नूतनानि वन्दे भारत एक्सप्रेस इत्याख्यानि रेलयानानि प्रवर्तितानि। तावत् तेषु रेलयानेषु नागपुर-पुणे-नगरयोः मध्ये प्रचाल्यमानम् एकं रेलयानमपि अन्तर्भवति। अत्र क्रमे महाराष्ट्रराज्यस्य मुख्यमन्त्री देवेन्द्र फडणवीसः अवदत् यत् नागपुरनगरात् पुणेनगरं प्रति वन्दे भारत एक्सप्रेस इत्याख्यस्य रेलयानस्य आरम्भः अभवत् इति सर्वेभ्यः आनन्दविषयः। असौ अग्रे अकथयत् यत् राज्यप्रशासनस्य आग्रहात् परं रेलमन्त्री एतस्यां दिशि यथानयं समुचितं निर्णयम् अगृह्णात्, अपि च तस्य निर्णयस्य कार्यान्वयनं प्रधानमन्त्रिणः हस्ताभ्यामेव जातम् इति। ट्रेन शुरू हुई है। पिछले समय हमने रेलवे मंत्री जी से मांग की थी, रेलवे मंत्री जी ने सकारात्मक उसमें निर्णय लेने की बात कही थी। माननीय प्रधानमंत्री जी के आशीर्वाद से और उन्हीं के हाथों से आज वो निर्णय कार्यान्वित हुआ है।
सबसे महत्वपूर्ण इस ट्रेन की बात यह है कि आज तक भारत में जितनी वंदे भारत ट्रेन शुरू हुई उसमें सबसे लॉन्ग डिस्टेंस ट्रेन ये नागपुर पुणे की है। 881 किलोमीटर का डिस्टेंस 12 घंटे में ये ट्रेन पूरा कर रही है। कर्नाटक महाराष्ट्र हरियाणा राज्यानां मुख्य कार्यपालकाधिकारिणां ज्ञापनात् परं निर्वाचनायोगेन तावत् ह्यः पुनरपि स्वनिर्णयः आम्रेडितः अस्ति। निर्वाचनायोगपक्षतः उक्तम् अभवत् यत् अधुना अपि यथासमयं घोषणापत्रं राहुल गान्धी समर्पयेत् आहोस्वित् देशसमक्षं क्षमायाः याचनं कुर्यात् इति। तावत् संसदि अद्यापि चर्चादिक्रमे कोलाहलस्य एव अनुमानं तावत् प्रकट्यमानमस्ति। मतदातृसूची प्रकरणादिकम् अवलम्ब्य विपक्षिसांसदाः अद्य संसदः आरभ्य निर्वाचनायोगं यावत् विरोधपरं पथप्रदर्शनं कुर्युः इति संसूच्यमानं। भाजपा इत्येतेन दलेन तावत् सविरोधमुक्तमस्ति यत् सर्वथा असमीचीनं हि संवैधानिकसंस्थाः आलक्ष्य एवं प्रश्नोत्थापनम् इति। प्राकृतिकापद्दुष्प्रभावितस्थले धराली क्षेत्रे साहाय्योद्धाराभियानं युद्धस्तरे प्रचलति। मुख्यमंत्री पुष्कर सिंह धामी इत्येतस्य दिङ्निर्देशानुसारं दुष्प्रभावितक्षेत्रेषु आवश्यकसामग्रीणां समुचितोपलब्धिः सुनिश्चितीकृता अस्ति। एतन्मध्ये आपद्दुष्प्रभावितजनेभ्यः जीवनोपयोगिनी वस्तूनि खाद्यपदार्थान् च समेत्य अनेकानि सौविध्यानि यथासम्भवं प्रदीयमानानि। तत्र च चिकित्सकीयसुविधाः उपलम्भयितुं विशेषज्ञाः चिकित्सकाः अपि अनारतं सेवारताः। तावत् मुख्यमन्त्रिणः पुष्कर सिंह धामी इत्येतस्य अनुसारम् अग्रिमदिनद्वये मार्गसम्पर्कसौविध्यस्य सामान्यीकरणं स्यात् अथ प्राकृतिकापदया जातायाः क्षतेः आकलनाय सङ्घटितायाः समितेः पार्श्वे 7 दिवसाः अपि निर्दिष्टाः सन्ति। निखिले अपि देशे स्वातन्त्र्यदिनसमायोजनसम्बद्धाः सर्वविधसज्जताः सवेगं विधीयमानाः। तावदेतस्मिन्नेव क्रमे गतदिने राजधान्यां नवदिल्ल्यां त्रिवर्णध्वजाश्रितं धावनपरम् आयोजनम् अपि अनुष्ठितम् अभवत्। ऑगस्ट मासस्य 15 दिनाङ्कात् नाम स्वातन्त्र्यदिनात् पूर्वं हर घर तिरंगा इत्येतस्य अभियानस्य अन्तर्गतं दिल्ली प्रशासनस्य मन्त्री आशीष सूदः त्यागराज क्रीडाङ्गणात् आरब्धं त्रिवर्णध्वजाश्रितं धावनसमायोजनम् आलक्ष्य हरितध्वजमपि प्रदर्शितवान्। संस्कृतप्रियाः दर्शकाः विश्व संस्कृत दिवस समायोजनात् परं संस्कृत सप्ताहस्य अनुषंगेण अनेके गणमान्याः संस्कृतं स्वविचारान् प्रस्तुवन्तः सन्ति। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः तावत् भारतीय ज्ञान परंपरा माहात्म्यदृष्ट्या संस्कृतस्य अध्ययन शोधाद्यनिवार्यतां सबलं निरूपितवान्। संस्कृत भाषा भारतीय ज्ञान परंपराया भारतीय संस्कृते च आधारभूता अस्ति। भारतीय संस्कृते संरक्षणार्थं संस्कृत भाषाया अध्ययनम् अतीव आवश्यकम्। अस्मिन् सप्ताहे वयं संस्कृतस्य महत्त्वं स्मरामः। संस्कृतवाङ्मयस्य अमृतधाराया च अनुभवं कुर्मः। विद्यालयेषु गृहेषु सर्वत्र संस्कृतस्य प्रचारं कुर्मः। संस्कृत शिक्षाया विकासाय राज्य सर्वकार्य सदा तत्पर अस्ति। अयं सप्ताह न केवलम् उत्सव अपितु संस्कृत संजीवनस्य आरम्भः अस्ति। अनेके प्रसिद्धाः अभिनेतारः अपि संस्कृतेन परोक्षापरोक्षतः प्रभाविताः प्रेरिताः अपि समये समये संस्कृतप्रशंसां कुर्वन्ति। तावत् कालीन भैया इत्यादि पात्राणां माध्यमेन स्वीयोत्कृष्टाभिनयकौशलेन सर्वत्र श्लाघितः श्रेष्ठः अभिनेता पंकज त्रिपाठी अपि संस्कृतश्लोकान् उच्चारयन् संस्कृतसप्ताहसमायोजने संस्कृतप्रियेषु जनेषु विशेषोत्साहं समुत्पादितवान्। नमस्ते, सुप्रभातम। जयतु संस्कृतम जयतु भारतम, भवतु भारतम विश्व पोषकम। पठामि संस्कृतम नित्यं, वदामि संस्कृतम सदा, ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृत मातरम्।
तावत् संस्कृतसप्ताहसमायोजनस्य ऐषमः क्रमे प्रसिद्धः क्रिकेट् क्रीडकचरः भूतपूर्वः भारतीयदलनायकः च अनिल कुम्बलेः अपि सपत्नीकः संस्कृतया वाचा एव संस्कृतविषये सर्वान् उद्बोधितवान्। वस्तुतः संस्कृतभारत्या एतस्मिन् क्रमे अनेके विशिष्टाः जनाः संस्कृतं प्रति विशिष्य प्रेरिताः सन्ति। तेषु एव जनेषु अनिल कुम्बलेः अथ तस्याः पत्नी चेतना कुम्बले इत्यसौ च विशिष्य अन्तर्भवतः। तावत् कुम्बले दम्पती निवेदितवान् विचारान् श्रुत्वा ज्ञात्वा च संस्कृतसप्ताहसमायोजनप्रसङ्गे संस्कृतविषये विशिष्य जनजागरणं जायेत इत्युद्देश्येन तदेव चलच्चित्राङ्कनं वयं सर्वेभ्यः संस्कृतानुरागिभ्यः प्रदर्शयामः। सर्वेभ्यः नमस्कारः। सर्वेभ्यः विश्वसंस्कृतदिनस्य संस्कृतसप्ताहस्य च हार्दाः शुभकामनाः। संस्कृतभाषा ज्ञानभाषा अस्ति, किन्तु बहु कठिना नास्ति। स्वल्पेन प्रयत्नेन वयं संस्कृतेन सम्भाषणं कर्तुं शक्नुमः। संस्कृतम् अस्माकम् अभिमानस्य विषयः। संस्कृतेन भारतस्य एकात्मता रक्षिता भवति। अस्माकं परम्पराम् अवगन्तुं संस्कृतम् अनिवार्यम्। मेधाशक्तिः स्मरणशक्तिः च संस्कृतेन वर्धते। अतः सर्वे अपि संस्कृतस्य अध्ययनम् अवश्यं कुर्वन्तु इति निवेदनम्। अधुना तु पठनार्थं बहवः उपायाः सन्ति। तेषाम् उपयोगं कुर्मः चेत् महान् लाभः भविष्यति। वदतु संस्कृतं, जयतु भारतं, जयतु संस्कृतं विश्वपोषकम्। संस्कृत दिवस सप्ताह माहात्म्य पुरस्करणादि संदर्भे न केवलं भारतीयाः प्रत्युत वैदेशिकाः अपि न कथमपि पृष्ठवर्तिनः। अत्र क्रमे विदेशस्थानां भारतवंशजानाम् अपि वैशिष्ट्यं। तावत् तेषु एव एकतमः ऑस्ट्रेलियादेशस्थः भारतवंशजः वार्तावार्तावल्योः संस्कृतप्रसारणवैशिष्ट्यमपि शुभकामनाप्रसङ्गे प्रस्तुतवान्। इयं संस्कृतवार्ता संस्कृतेन अस्मान् ऑस्ट्रेलिया देशे स्थितान् संस्कृतानुरागिणः भारतात् संयोजयति। यथा अतीतेषु वार्तावली अस्मान् नन्दयति स्म तथा भविष्ये अपि नन्दयतु। संस्कृतं जननी भूत्वा धारयत्यखिलं जगत्। संस्कृताद् एव सम्पृक्ता वयं भारतवंशजाः। दिल्ली प्रशासनस्य प्राच्यविद्याप्रतिष्ठानेन श्रीराम ऋषि संस्कृत गुरुकुल कराला इत्यत्र सांस्कृतिकमाहात्म्य प्रदर्शनम् उपलक्ष्य पथसञ्चलनसमारोहादीनाम् आयोजनं विहितम्। एतस्मिन् अवसरे गुरुकुलछात्रैः जयतु संस्कृतम् इत्युद्घोषैः सह करालाक्षेत्रस्य भ्रमणं विहितम् अथ समाजे तैः संस्कृतस्वरः विशिष्य संश्रावितः। संस्कृतसमारोहे एतस्मिन् प्राच्यविद्याप्रतिष्ठानस्य निदेशकः डॉक्टर जीतरामभट्टः प्रतिपादितवान् यत् भारतीयायाः संस्कृतेः तदाधृतज्ञानपरम्परायाः च आधारः संस्कृतम्। अतः प्रत्येकमपि भारतीयः कर्तव्यबोधदृष्ट्या संस्कृतं ज्ञातुं तद्व्यवहर्तुं च नूनं प्रयतेत इति। आनन्दपुरस्थे श्री सद्गुरु संकल्प संस्कृत वेद विद्यापीठे संस्कृत सप्ताहानुगुणं विविधाः कार्यक्रमाः आयोज्यमानाः। यतः संस्कृतं न भाषामात्रं प्रत्युत प्राचीनज्ञानविज्ञानाध्यात्मानां कोशस्वरूपम्। अतः एतस्य भाषाविशेषस्य संरक्षणं संवर्धनं च अस्माकं सांस्कृतिकरिक्थजाताय अनिवार्यम् इत्युद्देश्येन सह विद्यापीठे समेषां हि सांस्कृतिकादिकार्यक्रमाणाम् आयोजनं जायमानम्। समग्रस्यापि आयोजनस्य लक्ष्यं तु भारतीयसंस्कृतेः सर्वतः अभिवर्धनम् अथ संस्कृतगतज्ञानविज्ञानराशेः सर्वत्र प्रसारणमस्ति। वस्तुतः संस्कृतं राष्ट्रस्य आत्मा, वेदानां जननी, संस्कृतिसभ्यतागतज्ञानस्य आद्यं च स्रोतः इत्येतदेव तथ्यमत्र विविधकार्यक्रमैः परिलक्ष्यमाणम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। घर घर तिरंगा, हर घर